माननीय अध्यक्ष महोदय, लोकसभाया एतस्मिन् त्रिदिवसीय स्वतंत्र अधिवेशने भवान् मम स्ववक्तव्यदानस्य सुयोगं दत्तवान् इति हेतोः अहं भवतः कृते कृतज्ञता ज्ञापनं करोमि। एषः ऐतिहासिक विधेयकः नारी शक्ति बंधन अधिनियम 2033 संवत्सरे सितंबर मासस्य 29-20 दिनांके अस्मिन् संसदि स्थापितः अभवत्। प्रायतः सर्वसम्मतः गृहीतः अभवत्। संसदि एनडीए सर्वकारीय दलस्य 2/3 संख्यागरिष्ठता अभावे अपि एतत् बिल संविधानस्य 128तम संविधान संशोधन माध्यमेन प्रायतः सर्वसम्मतिक्रमे गृहीतः अभवत्। एतद्द्वारा संसदि एकस्य उज्ज्वल प्रेरणाप्रद उदाहरणं स्थापितवान्। एतदर्थं मान्यवरः प्रधानमंत्री समस्त दलीय सदस्यानां कृते शोकीय अभिनंदनं ज्ञापितवान्, धन्यवादार्पणमपि कृतवान्। प्रायतः दीर्घ वर्षाणां प्रलंबित संघर्ष यात्रा अनन्तरम् एतद् बिल गृहीत कारणतः मान्यवर प्रधानमंत्री श्रीमान नरेंद्र मोदी महोदयेन लोकसभां प्रति निजस्य कृतज्ञता प्रकट्य कथितवान् यः भारतस्य संसदीय यात्रायाः एकः स्वर्णिमः क्षणः अभवत्। एतस्य स्वर्णिमः क्षणस्य अधिकारिणः संसदः समस्त सदस्याः, समस्त दलस्य सदस्याः, समस्त दलस्य नेतारः भवन्ति। एतदर्थम् अहम् अद्य भवतः माध्यमेन मम कृतज्ञता ज्ञापनं करोमि, यतः एतस्य गुरुत्वपूर्ण तथा महत्वपूर्ण निर्णयद्वारा देशस्य मातृशक्ति मध्ये एक नूतन शक्तिसञ्चारः अभवत्। तथा च अद्य राज्यसभायाम् एतस्य ग्रहणानन्तरं देशस्य मातृशक्तेः आत्मविश्वासवर्धनं भविष्यति। तद्देशम् उन्नतेः तथा सम्मानस्य नूतन शिखरं स्पर्शं कारयिष्यति इति एक अकल्पनीय अप्रतिम शक्तिरूपेण आविर्भूतं भविष्यति इति मम दृढीयान् विश्वासः। लोकसभायाः अध्यक्ष माननीय श्री ओम बिरला महोदय नारीशक्ति बंधन अधिनियम एक स्वतंत्र सांविधानिक सुधारः यह एतं परिवर्तनं संस्थागतं रूपं दत्तवान् इति कथितवान्। एषः नूतन संसदः प्रथम विधेयकः यह संसदि तथा राज्य विधानसभायां महिलानां कृते 1/3 आरक्षणं सुनिश्चितं करोति इति सः सगर्वम् उक्तवान्। बाबा साहेब भीमराव अम्बेडकर महोदयेन उक्तं जनवरी मासस्य 26 दिनांके 1950तमे वर्षे राजनीतिक समानता प्राप्तिं भविष्यति, परंतु आर्थिक क्षेत्रे असमानता, सामाजिक क्षेत्रे असमानता अपि स्थास्यति। तत्परवर्ती सर्वकारेण दूरीं करिष्यति, दूरीकरणार्थं प्रयत्नं भवेत्। एतत् दायित्व संभवतः वर्तमानस्य प्रधानमंत्री श्रीमान नरेंद्र मोदी महोदय, गृहमंत्री श्रीमान अमित शाह महोदय निर्वाहं कृत्वा एक ऐतिहासिकं कार्यं कृतवान्। आरक्षणं कस्य कृते? यह दुर्बल। किं नारी दुर्बल वा? नारी दुर्बला न भवति। नारी साक्षात् महाशक्ति, सर्वशक्तिमयी। अस्माकं वैदिक परंपरायां नारी शक्ति रूपेण स्वीकृता। ब्रह्मदेवस्य शक्ति भवति गायत्री देवी, विष्णोः शक्ति भवति लक्ष्मी देवी, शिवस्य शक्ति भवति दुर्गा माता, इंद्रस्य शक्ति भवति इंद्राणी। परंतु दीर्घवर्षस्य पराधीनता, दासत्व कारणतः, अन्याय अत्याचार वशीकरण कारणतः तस्य शक्ति सामर्थ्य विस्मृतवती। अतः तस्य अंतर्निहित शक्तेः जागरण करणीयम्। आत्मानं दुर्बला इति चिन्तयन्ति शक्तिमयी नारी, तस्य अंतर्निहित शक्तेः उद्बोधनम् आवश्यकम्। एषः विधेयक तस्या दिशि एक महत्वपूर्ण पदक्षेप। शकटः एकेन चक्रेण न चलति। उड्डयन निमित्तं पक्षी डेणाद्वयं पक्षद्वयम् आवश्यकतां करोति। तथा समाजस्य प्रायशः 50% महिलानाम् उपस्थिति कारणात् तासाम् उपेक्षां कृत्वा समाजस्य सामग्रिक अभ्युत्थानस्य आशा सुदूरपराहता भवति। अस्माकं वैदिक परंपरायां कथितम् अस्ति मातृदेवो भव, पितृदेवो भव, आचार्य देवो भव, अतिथि देवो भव। अर्थात माता भवतः ईश्वर भवतु, पिता भवतः ईश्वर भवतु, आचार्य भवतः ईश्वर भवतु, अतिथि भवतः ईश्वर भवतु। स्वामी विवेकानंदेन एतेन सह संयोजितवान् मूर्ख देवो, दरिद्र देवो।
अर्थात मूर्ख दरिद्रस्य भवतो ईश्वर भवतु। कृपया समाप्त करें। पुनः कथितमस्ति उपाध्यायान् दशाचार्य आचार्याणां शतं पिता सहस्राणां पितृमाता गौरवात् अतिरिच्यते। अर्थात उपाध्यायात् आचार्यस्य गौरव 10 गुणम् अधिकम्, आचार्यात् पितृदेवस्य गौरव 7 गुणम् अधिकम्, पितृदेवात् मातुः गौरव 1000 गुणम् अधिकम्। अर्थात अस्माकं देशे मातृशक्तेः गौरव सर्वदा स्वीकृतम्। भगवान श्रीरामचंद्रेण उक्तम् अपि स्वर्णमयी लंका न मे लक्ष्मण रोचते जननीं जन्मभूमिश्च स्वर्गादपि गरीयसी। एतस्मात् अस्माकं परंपरासु मातृशक्तेः गौरवं सर्वोपरि वर्तते। एतदेव स्पष्टं ज्ञायते। वैदिक परंपरायां दैवी साम्राज्ये त्रय अति शक्तिशाली मंत्रालयः मातृशक्ति निकटे प्रदत्तः अस्ति। अर्थ मंत्रालय लक्ष्मी देव्याः कृते, शिक्षा मंत्रालय नहीं 2 मिनट, शिक्षा मंत्रालय सरस्वती देव्याः कृते, रक्षा मंत्रालय दुर्गा देव्याः कृते समर्पिता अस्ति। एतस्मात् वैदिक नार्याः स्थानं कियदुपरि आसीत् ज्ञातुं शक्यते। बहुत से स्पीकर हैं, इसलिए कृपया समय मनु महाराजेन उक्तम् समय की न गृहमित्याहु गृहिणी गृहमित्यते। अर्थात प्रासाद गृह न भवति, यत्र गृहिणी वर्तते तत्र गृह भवति। तथैव स कथयति यत्र नार्यस्तु पूज्यते रमन्ते तत्र देवता। अर्थात यत्र नार्याणां पूजा भवति तत्र देवता विहारं कुर्वन्ति। प्राचीन काले अस्माकं देशे अनेक महिला विभिन्नेषु क्षेत्रेषु असामान्य सामर्थ्य लाभं कृत्वा पुरुषान् अतिक्रम्य अग्रे गतवत्य। पुरुषान् पश्चात् स्थापितवन्तः। गार्गी, मैत्रेयी, विश्वभारा, घोषा, अपाला, मदालसा आदि विश्व प्रसिद्ध ऋषिकाः मंत्रदृष्टार वेदानं भवन्ति। विश्व प्रसिद्धेन ब्रह्मज्ञानी महर्षिण याज्ञवल्क्येन सह गार्गीदेव्याः वितर्क अतीव बौद्धिक उत्कर्षस्य प्रतिपादक महाराणी मदालसा तस्याः 3 पुत्रान् जन्मानन्तरं दोलायमानं कृत्वा शुद्धोऽसि बुद्धोऽसि निरञ्जनोऽसि संसारमाया परिवर्जितोऽसि इति कथित्वा तासाम् अन्तरे वैराग्यभावस्य प्रचण्ड जागरणं कृत्वा तासाः सन्यासी भवन्ति। सुभद्रा, कैकेयी, झांसी रानी की लक्ष्मीबाई, अहल्याबाई, सुखदेवी, चन्नम्मा आदयः वीरांगनाः नार्यः युद्ध क्षेत्रे अप्रतिमं पराक्रमं तथा शासन क्षेत्रे अद्भुत पारदर्शिता प्रदर्शनं कृतवत्यः। कर्णावती, पद्मावती, पद्मिनी प्रभृति वीरांगनानां नेतृत्वेन सहस्रं राजपुत्ररमण्यः जौहरस्य मिनिटद्वयम् अग्नौ आत्मनः भस्मीकृत्य धर्मस्य पतिव्रताया रक्षार्थं च कृतवत्यः। समाजसेवायां राजनीतिक क्षेत्रे सरोजिनी नायडू, कस्तूरबा, विजयलक्ष्मी पंडित, मालती चौधरी, रमादेवी आदयः नार्यः अन्यासां कृते उदाहरणं सृष्टिकृतवत्यः। देशस्य स्वाधीनतार्थं प्रीतिलता देवी, स्वर्णलता देवी, दुर्गाबाई, मातंगिनी हजरा, लक्ष्मीबाई आदयः क्रांतेः शंखनादं कृत्वा समाप्त करें। आपको बार-बार आग्रह कर रहा हूं, आप सबका नाम लेने से क्या है? दुर्बार संघर्षं कृत्वा वन्दे मातरं मंत्रोच्चारणेन भारत गगनं प्रकम्पितं कृत्वा पाषाणेन जीवन समर्पणं कृतवत्यः। अथवा ब्रिटिश बाहिन्या सह संघर्षं कृत्वा निज शरीरं खण्डविखण्डितं कृत्वा देशस्य कृते रक्ताञ्जलि अर्पितवन्तः। महिला राष्ट्रपति प्रधानमंत्री सुश्री प्रियंका जारकीहोली जी, आप समाप्त नहीं कर रहे हैं, आपसे आग्रह कर रहा हूँ अपनी बात कह Speaker sir, I stand before you today to voice a profound concern regarding the proposed delimitation bill 2026. Well, the periodic. एक मिनट रुक जाए, अपनी बात को समाप्त कर दो। समाप्त करें ना, अब आप केवल सबकी लिस्ट पढ़ेंगे तो क्या फायदा? समर्थन करें, माइक है। महिला राष्ट्रपति, प्रधानमंत्री, मुख्यमंत्री, मंत्री, सांसद, विधायक, पंचायत मुख्य, विचारपति, जिला आरक्षी अधिकारी, आरक्षी महानिर्देशक, सैन्य सेनाधिकारी, शिक्षिका, अध्यापिका, उसको पढ़िए मत सर, उसको पढ़ा हुआ मान लिया जाएगा। यदि रूपेण निजस्य दक्षतां प्रदर्शितवत्यः पुनः साध्वी प्रशिक्षा रूपेण प्रतिभा प्रदर्शितवत्यः किन्तु विधानसभायां संसदि च तासां प्रतिनिधित्व अति नगण्य भवति। अतः एष विधेयक अतीव गुरुत्वपूर्ण। वयं प्रथमदिनात् अभ्यो यूनिवर्सल एडल्ट फ्रांचाइज माध्यमेन महिला पुरुषैः सह समरूपेण मतदान दत्तवन्तः। अमेरिका स्वाधीनतायाः प्रायशः 174 वर्षात् परम् एतम् अधिकारं दत्तवती। इंग्लैंड देशोऽपि पर्यायक्रमेण अधिकारं, परन्तु